10th shloka. Words. Sarvatmattvamiti. सर्वात्मत्वमिति स्फुटीकृतमिदं. स्फुटीकृतमिदं यस्मादमुष्मिंस्तवे. यस्मादमुष्मिंस्तवे तेनास्य श्रवणात् तदर्थमननात् if we join श्रवणात् तदर्थमननात् ध्यानाच्च संकीर्तनात् full line. तेनास्य श्रवणात् तदर्थमननात् ध्यानाच्च संकीर्तनात्. तेनास्य श्रवणात् तदर्थमननात् ध्यानाच्च संकीर्तनात्. सर्वात्मत्व महाविभूतिसहितं will join सर्वात्मत्व महाविभूतिसहितं स्यादीश्वरत्वं स्वतः. full line. सर्वात्मत्व महाविभूतिसहितं स्यादीश्वरत्वं स्वतः. सर्वात्मत्व महाविभूतिसहितं स्यादीश्वरत्वं स्वतः. सिद्ध्येत् तत्पुनरष्टधा परिणतं चैश्वर्यम् अव्याहतम्. if we join चैश्वर्यमव्याहतम्. full line. सिद्ध्येत् तत्पुनरष्टधा परिणतं चैश्वर्यमव्याहतम्. सिद्ध्येत् तत्पुनरष्टधा परिणतं चैश्वर्यमव्याहतम्. with tune. सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिंस्तवे तेनास्य श्रवणात् तदर्थमननात् ध्यानाच्च संकीर्तनात्. सर्वात्मत्व महाविभूतिसहितं स्यादीश्वरत्वं स्वतः. सिद्ध्येत् तत्पुनरष्टधा परिणतं चैश्वर्यमव्याहतम्. full shloka. सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिंस्तवे तेनास्य श्रवणात् तदर्थमननात् ध्यानाच्च संकीर्तनात्. सर्वात्मत्व महाविभूतिसहितं स्यादीश्वरत्वं स्वतः. सिद्ध्येत् तत्पुनरष्टधा परिणतं चैश्वर्यमव्याहतम्. सिद्ध्येत् तत्पुनरष्टधा परिणतं चैश्वर्यमव्याहतम्.